नमस्ते प्रिय प्रेक्षक अत्र कल्याणवर्मण विरचितात् सारावली नाम ग्रन्थात् समुद्रदात् 18 अध्यायात् स्वीकृतः 13तमः श्लोकः अहमत्र पठामि। वदबन्धनरोगार्तो विद्वान् लोके सुपूजितो भवति निस्सो विकलशरीरः कुजशशबुधशुक्रमन्दै स्यात्। अतः श्लोकस्य सारांशः ईदृशरीत्या अहं करोमि, भवन्तः शृण्वन्तु। योगेऽस्मिन् जातः नरः कीदृशः नरः भवति? सः वदबन्धनरोगार्थः भवति। सः वधेन बन्धनेन रोगेण च आर्तः दुःखितः पीडितः भवति। वधशब्देन अस्य प्रयासः इत्यर्थः अवगन्तुं शक्यते। अतः प्रयासेन अतः एव दारिद्र्येण तथा बन्धनेन च सः पीडितः भवति इत्यर्थः। सः जनः एतैः पीडितः नरः भवति इत्यर्थः। पुनः सः लोके सुपूजितः भवति। सुपूजितः इत्यस्य सुष्ठुपूजितः भवति। जनैः समीचीनरीत्या पूजनीय अर्हः भवति अयं नरः इत्यर्थः। पुनः सः विद्वान् भवति। अस्य विद्वत्वगुणादेव जनाः तं पूजयन्ति इत्यर्थः। पुनः सः निस्वः भवति। निर्गतं स्वं यस्य सः निस्वः, सः धनरहितः भवति। सः धनेन परित्यक्तः भवति इत्यर्थः। पुनः सः नरः विकलशरीरः भवति। विकलं शरीरं यस्य सः विकलशरीरः, अस्य शरीरे वैकल्यं भवति, वैकल्ययुक्तः नरः भवति अयम् इत्यर्थः। अतः एषः योगः अस्य पाण्डित्यमस्ति, तथापि अस्य अवस्था कष्टा एव भवति इति आचार्यः सूचयति। धन्यवादः।